इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। नवदिल्ल्यां नागरिक उड्डयन विषयिके द्वितीये एशिया प्रशान्त मन्त्रिस्तरीय सम्मेलने प्रधानमन्त्रिणा नरेन्द्र मोदिना भागं गृहीतम्। रक्षामन्त्री राजनाथ सिंहः अवदत् यत् तरंगशक्तेः उद्देश्यं देशस्य सैन्यक्षमतायाः प्रदर्शनं सहभागिदेशानां मध्ये अन्ताराष्ट्रिय सहयोगस्य सुदृढीकरणं च अस्ति। आयुषमन्त्रालयेन तृतीयतमस्य विशिष्टाभियानान्तर्गतं 13,000-ततोऽधिकाः जनसमस्याः निराकृताः। भारतीय ऋतुविज्ञान विभागेन श्वस्तनं यावत् उत्तराखण्डप्रदेशे प्रचण्डवृष्ट्याः रेड अलर्ट इति रक्तसञ्चेतना घोषितास्ति। अपि च हॉकी क्रीडायां चीनदेशस्य हुलुनवियर नगरे पुरुषाणाम् एशियन हॉकी क्रीडा चषकस्य प्रतियोगितायां भारतेन कोरियादलम् एकक्रीडनाङ्कं विरुध्य क्रीडनाङ्कत्रयैः पराजितम्। अथ वार्ताः विस्तरेण। नवदिल्ल्याः भारतमण्डपम् इत्यत्र नागरिक उड्डयन विषयिके द्वितीये एशिया प्रशान्त मन्त्रिस्तरीय सम्मेलने प्रधानमन्त्रिणा नरेन्द्र मोदिना भागं गृहीतम्। कश्चित् कालानन्तरमेव प्रधानमन्त्री सर्वैः सदस्य राष्ट्रैः सह दिल्ली घोषणा इत्यस्य स्वीकरणाय उद्घोषणां करिष्यति। दिल्ली घोषणा क्षेत्रस्य विमानयानक्षेत्रस्य उन्नत्यै दूरदर्शी मार्गचित्रम् अस्ति। इतः पूर्वं नागरिक विमानयान मन्त्री राममोहन नायडूवर्यः ह्यः नवदिल्ल्यां सम्मेलनस्य उद्घाटनम् अकरोत्। श्री नायडुः नागरिक विमानयान विषये एशिया प्रशान्त मन्त्रिस्तरीय सम्मेलनस्य अध्यक्षत्वेन निर्वाचितः अभवत्। 2035-तमवर्षपर्यन्तं 350 कोटि वार्षिक यात्रिकान् समायोजयितुम् एशिया प्रशान्त विमानयान आधारिक संरचनायां व्यूहात्मक निवेशस्य आह्वानम् अकरोत्। 2025-तमवर्षपर्यन्तं विमानयान कार्यक्षेत्रे महिलानां सहभागित्वं 25% यावत् वर्धयितुं भारतस्य लक्ष्यम् अस्ति इति सः अवधानं दत्तवान्। रक्षामन्त्री राजनाथ सिंहः अद्य अवदत् यत् देशस्य रक्षाक्षेत्रम् आत्मनिर्भर भारतस्य नूतन संकल्पेन सह द्रुतगत्या अग्रे गमिष्यतीति। अद्य राजस्थानस्य जोधपुरे प्रचलितस्य बृहत्तमस्य बहुराष्ट्रियस्य वायु अभ्यासस्य तरंगशक्तेः द्वितीयचरणे आयोजिते वायुप्रदर्शनस्य साक्ष्यं स्वीकृत्य मन्त्री अवदत् यत् तरंगशक्तेः उद्देश्यं देशस्य सैन्यक्षमतायाः प्रदर्शनं सहभागिदेशानां मध्ये अन्ताराष्ट्रिय सहयोगस्य सुदृढीकरणं च अस्ति इति। तरंग शक्ति के माध्यम से हमने अपनी पार्टनर कंट्रीज के साथ अपने डिफेंस टाइज को और भी मजबूत किया है। साथियों, आज हमारे बीच कई सारी फ्रेंडली फॉरेन डिग्निटरीज भी यहाँ पर उपस्थित हैं। मैं उनसे यह भी कहना चाहूंगा कि आप लोग जब भी भारत आए हैं तो भारत की एरोस्पेस इंडस्ट्री को अच्छे से देखिए, इसका अध्ययन करिए। यह मेरा आप लोगों से विनम्र निवेदन है। सः मित्रराष्ट्राणि उद्भूत वैश्विक समस्याः अभिलक्ष्य सहभागितां नूतनोन्नतिं प्रति नेतुम् आह्वयत्। अभ्यासस्य समये रक्षामन्त्री राजनाथ सिंहः IDAX इत्युक्ते भारत रक्षा उड्डयन प्रदर्शनी 24 इत्यस्य उद्घाटनम् अकरोत्। जोधपुरनगरे IDAX इत्यस्य संस्करणस्य उद्देश्यं भारतीय विमानयान उद्योगानां स्वदेशीय कौशलस्य अदम्य भावनायाश्च प्रदर्शनम् अस्ति। आयुषमन्त्रालयेन तृतीयतमस्य विशिष्टाभियानस्य अन्तर्गतं 13,000-ततोऽधिकाः जनसमस्याः निराकृताः। अस्य अभियानस्य उद्देश्यं कार्यस्थले स्वच्छतायाः परिपालनम् अभिवृद्धिः च अस्ति इति मन्त्रालयः अवदत्। मन्त्रालयः इदानीं विशेष अभियानस्य चतुर्थचरणस्य कृते सज्जः अस्ति। आगामी अभियानस्य भागरूपेण आयुषमन्त्रालयः स्वच्छम् अवकरमुक्तं च भारतं कर्तुं सर्वेभ्यः प्रतिज्ञां ज्ञापयिष्यति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति।
विज्ञान प्रौद्योगिकी राज्यमन्त्री डॉ जितेन्द्र सिंहः अद्य अवदत् यत् भारतदेशः जैव प्रौद्योगिक्याधारितस्य जैवक्रान्तेः रोमाञ्चकर समये प्रवेशं कुर्वन् अस्तीति। नवदिल्ल्याः भारतमण्डपम् इत्यत्र ग्लोबल बायो इंडिया 2024 इति सम्बोधयन् डॉ सिंहः अवदत् यत् जैवक्रान्तिः भारतस्य कृते तथैव प्रभावं जनयितुं शक्नोति यथा एकदा पाश्चात्यदेशानां कृते IT क्रान्तिः आसीत्। ग्लोबल बायो इंडिया 2024 इत्यस्य विषये मन्त्री अवदत् यत् एतत् मन्त्रालयानां राज्यसर्वकाराणां स्टार्टअप संस्थानां शोधकर्तॄणां बायो क्लस्टर संस्थानां निवेशकानां अन्ताराष्ट्रिय संस्थानां नीतिनिर्मातॄणां उद्योगनेतॄणाम् इत्यादीनां विविध संस्थानां कृते व्यापार सम्पर्क मञ्चरूपेण कार्यं करिष्यतीति। केरल राज्येण अद्य तिरुवनन्तपुरम नगरे राष्ट्रस्य राज्य वित्तमन्त्रिणाम् एकदिवसीयं सम्मेलनम् आयोजितम्। तेलंगाना, कर्णाटक, पंजाब, तमिलनाडु राज्यानां मन्त्रिणः सम्मेलनेऽस्मिन् भागं भजितवन्तः। सम्मेलने 16तमस्य वित्त आयोगस्य विषये अपि केन्द्रराज्यसर्वकारयोः वित्तीय सम्बद्धेषु अन्येषु विषयेषु च चर्चा जाता। केरलस्य मुख्यमन्त्री पिनराई विजयनः सम्मेलनस्य उद्घाटनं कुर्वन् अवदत् यत् राज्येण 15तमं वित्त आयोगं प्रति स्वकीय ज्ञापनपत्रे राज्याणां कृते वितरितः करांशः आयस्य 50% यावत् वर्धनीयः इति आग्रहः कृतः आसीत्। सः राज्याणां मध्ये करस्य सन्तुलितं वितरणम् अपि प्रार्थयत्। सः इतोपि अकथयत् यत् केन्द्रेण आरोपितः उपकरः अधिभारश्च वर्धमानां प्रवृत्तिं दर्शयति यया विभाजकेषु करसमूहेषु राज्याणाम् अंशः संकुचितः अभवत्। अस्मिन् सम्मेलने अनेके मन्त्रिणः उपस्थिताः आसन्। राजस्थानस्थे जगद्गुरु रामानन्दाचार्य संस्कृत विश्वविद्यालये संस्कृत भाषायाः संवर्धनम् अभिलक्ष्य अनेके संस्कृत शिक्षकाः सम्मानिताः। यत्र 3 शिक्षिकाः 10 च शिक्षकाः स्वकीये क्षेत्रे नवाचार पुरस्सरं संस्कृत माध्यमेन शिक्षणाय प्रशिक्षणाय च सम्मानानि अलभन्। अवसरेऽस्मिन् अध्यक्षतां निर्वहता कुलपतिना प्रोफेसर रामसेवक दुबे इत्यमुना उक्तं यत् शिक्षकस्य सम्मान परंपरा प्राथम्येन गुरुशिष्य परंपरया संस्कृतेनैव संस्थापिता। अस्याः परंपरायाः वाहिका संस्कृत भाषा अस्तीति। भारतीय ऋतुविज्ञान विभागेन अद्य श्वः च उत्तराखण्ड प्रदेशे वृष्ट्याः रेड अलर्ट इति रक्त संचेतना घोषितास्ति। आकाशवाण्या सह वार्तालापं कुर्वन् ऋतुविज्ञान विभागस्य वरिष्ठ वैज्ञानिकः RK जेनामणिः अवदत् यत् वायव्य मध्यदेशस्य उपरि वर्षर्तुः क्रमेण उत्तरदिशं प्रति ईशानदिशं प्रति च गच्छन्ती अस्ति। फलतः उत्तरप्रदेशस्य विभिन्नेषु भागेषु समीपस्थेषु क्षेत्रेषु च आगामी दिनद्वये प्रचण्डवृष्टिः भविष्यति। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य पेरिस पैरालम्पिक क्रीडायां भागं भजता भारतीयदलेन सह संवादः कृतः। श्रीमोदी पदकविजेतृभ्यः प्रतिभागिभ्यश्च अस्यां प्रतिष्ठितायां क्रीडास्पर्धायां तेषां प्रदर्शनस्य च कृते प्रशंसां कृतवान्। पैरालम्पिक क्रीडायां भारतं 7 सुवर्णपदकानि 9 रजतपदकानि 13 कांस्यपदकानि च समेत्य 29 पदकानि जित्वा स्वस्य सर्वोत्तमं प्रदर्शनम् अकरोत्। क्रीडामन्त्री मनसुख मांडविया भारतस्य पैरालम्पिक समित्याः अध्यक्षः देवेन्द्र झाझरिया च संवादस्य समये उपस्थिताः आसन्। हॉकी क्रीडायां चीनदेशस्य हुलुनवियर नगरे पुरुषाणाम् एशियन हॉकी क्रीडा चषकस्य प्रतियोगितायां वर्तमानस्य विजेतृदलेन भारतेन कोरियादलम् 1 क्रीडनाङ्कं विरुध्य क्रीडनाङ्कत्रयैः पराजित्य क्रमेण चतुर्थं विजयम् अधिगतम्। हरमनप्रीत सिंहः अरिजित सिंहश्च भारतस्य कृते क्रीडनाङ्कान् समर्जितवन्तौ। इदानीं भारतं शनिवासरे अन्तिमायां श्रृङ्खला क्रीडायां स्वकीयेन चिरप्रतिद्वन्द्विना पाकिस्तानेन सह क्रीडाद्वन्द्वं करिष्यति। 6 दलानाम् इयं प्रतियोगिता राउण्ड रॉबिन इति प्रकारेण क्रीड्यते, यत्र शीर्ष 4 दलानि सितम्बरस्य 16 दिनाङ्के उपान्त्यचक्राय अर्हाणि भविष्यन्ति इति वार्ताः।